भवतः गृहम् अतीव सुन्दरमस्ति। धन्यवादः। आगच्छतु, उद्यानं दर्शयामि। गायत्री, भवती अपि आगच्छति वा? आगच्छामि, गच्छामि। एषः आम्रवृक्षः। एते वृक्षाः कदा आरोपिताः? गतवर्षे। अन्येपि बहुविधाः वृक्षाः सन्ति। एषा मल्लिकालता खलु? आम्, एताः सर्वाः मल्लिकालताः। तत्र पश्यतु, बहूनि पुष्पाणि अपि सन्ति। ओहो, सुन्दराणि सन्ति। एतानि पनसफलानि न पक्वानि। आगच्छतु। ओ, गम्भीराणि तु पक्वानि सन्ति। सत्यम्, आनयिष्यामः। तानि बहुबीजफलानि खलु? आम्, बीजपूरफलानि इत्यपि तेषां नाम। तानि अतीव मधुराणि भवन्ति। भवतां गृहं यथा तथा उद्यानमपि अतीव सुन्दरमस्ति। धन्यवादः।